अस्माकं संस्कृतोत्सववेलायां मम भाषणविषयः भवति कार्षिकवृत्तेः प्राधान्यः इति। सर्वेषामपि जन्तूनां जीवसन्धारणार्थम् अन्नम् आवश्यकं। चिराय तादृशम् अन्नं प्रदाय अस्मत् पोषणं कुर्वतीम् अस्मत् मातरं वयं विस्मृतवन्तः। अद्य तु अस्माकं दृष्टौ भूमिः न माता न वा देवता। तादृशः दिव्यसङ्कल्पः अद्य प्रणष्टः। अद्यतनानां दृष्टौ माता भूमिः केवलं धातुलवणादीनां राशिः परिणता। अस्माकं कार्यालये एव अस्मभ्यम् अन्नं प्रयच्छति, न खलु भूमिः अयम् अस्माकं विश्वासः। अक्षेर्मादिव्यः कृषिमित्कुरुष्व वित्तेरमस्व बहुमन्यमानः इत्यनेन ऋग्वेदे अन्तर्गतः अयं मन्त्रः लौकिकजीवितस्य प्राधान्यं प्रख्यापयति। द्यूते नष्ट सर्वस्वं जीवितम् अन्धकारमयं कुर्वाणम् एकं नरं ऋषिः एवम् उपदिशति। त्वं द्यूतात् विरमा कृषिं कुरुष सम्पत्तिम् आनन्दं च अनुभवः। एवं समाजे आदरणीयो भव, कृषौ एव सम्पत् वर्तते। ऐतिहासिककाले अपि शिक्षायां कृषेः प्राधान्यः आसीदिति महाभारतात् वयं जानीमः। प्राणिनां भूस्पर्शात् आरभ्य अन्त्यश्वासपर्यन्तं शरीरधारणाय पोषणाय च अत्यन्तापेक्षितम् अन्नमेव। कालं यथा यथा पुरः गच्छति तथा तथा जीवितसम्बन्धाः सर्वेऽपि समूल परिवर्तनविधेयः भवति। वयम् अद्य वैदिककाले न जीवामः। पुरातनकालीनजीवितप्रश्नाः नैव सन्ति अस्माकम् अद्यतने काले। बहवः कालात् आरभ्य वृत्तेः दुर्लभताम् अधिकृत्य भारते सर्वत्रापि महत् आक्रन्दनं श्रूयते। अस्मिन् राष्ट्रे वस्तुतः वृत्तेः दुर्लभता नास्त्यैव, किन्तु समाजस्य दृष्टौ वृत्तिः नाम कर्मचारिता एव। कार्षिकवृत्तिः अस्माकं संस्कारवाहिनी भवति। कृषिकर्मं श्रेष्ठकर्मम् इति मत्वा सर्वे कृषिकार्ये ताल्पर्यं प्रकटयन्तु। इदानीं साङ्केतिकविद्या उपकरणानि च परिवर्तितुं नूतनमातृकाः कार्षिकवृत्तेरपि प्रचलन्ति। युवजनाः कार्षिकवृत्तेरपि ताल्पर्यं प्रकटयन्तु। साङ्केतिकविद्यायाः विकासः इव कार्षिकमण्डलस्य विकासं कर्तुं सर्वे सज्जाः भवन्तु। सर्वकारः अधिकं धनं कृषिविकसनार्थं विनियोक्तव्यम्। एवं चेत् अस्माकं राष्ट्रं कार्षिकराष्ट्रत्वेन अपि सम्पन्नं भविष्यति। भूमौ कृषिकर्मं कृत्वा धान्यादीन् उत्पादयितुं कृषिवलः एव आवश्यकाः। तथैव राष्ट्रं पुरोगतिं प्राप्स्यति। कर्षकेभ्यः सर्वविधान्यपि प्रोत्साहनानि देयानि। एवं चेत् अस्माकं राष्ट्रं कार्षिकराष्ट्रत्वेन इति सम्पन्नं भविष्यति इति उक्त्वा अहं विरमामि। धन्यवादः।